वायुपुराणम् पूर्वार्धम् अष्टादशोऽध्यायः यति प्रायश्चित्तविधिः। वायुर्वाच अत ऊर्ध्वम् प्रवक्ष्यामि यतीनामिह निश्चयम् प्रायश्चित्तानि तत्त्वेन यान्यकामकृतानि तु अत कामकृतेऽप्याहुः सूक्ष्मधर्मविदो जनाः पापं च त्रिविधं प्रोक्तं वाङ्मनःकाय सम्भवम् सततं हि दिवारात्रौ येनेदं भज्यते जगत् न कर्माणि न चाप्येष तिष्ठत्येति पराश्रुतिः क्षणमेव प्रयोज्यन्तु आयुषस्तु विधारणात् भवेद्धीरो प्रमत्तस्तु योगो हि परमं बलम् न हि योगात् परं किञ्चिन्नराणामिह दृश्यते तस्माद्योगं प्रशंसन्ति धर्मयुक्ता मनीषिणः अविद्यां विद्यया त्यक्त्वा प्राप्यैश्वर्यमनुत्तमम् दृष्ट्वा परा परं धीराः परं गच्छन्ति तत्पदम् व्रतानि यानि भिक्षूणां तथैवोपव्रतानि च एकैकापक्रमे तेषां प्रायश्चित्तं विधीयते उपेत्य तु त्रयं कामात् प्रायश्चित्तं विनिर्दिशेत् प्राणायामः समायुक्तं कुर्यात् सान्तपनं तथा ततश्चरति निर्देशं कृच्छ्रस्यान्ते समाहितः पुनराश्रममागम्य चरेद्भिक्षुरतन्द्रितः न मर्मयुक्तं वचनं हिनस्तीति मनीषिणः तथापि च न कर्तव्यः प्रसङ्गो हेष दारुणः अहोरात्राधिक कश्चिन्नात्यधर्म इति श्रुतिः हिंसा हेषा परा सृष्टा दैवतैर्मुनिभिस्तथा यदेतद्रवीणं नाम प्राणा एते बहिश्चराः सत्तस्य हरति प्राणान् यो यस्य हरति धनम् एवं कृत्वा स दुष्टात्मा भिन्नवृत्तो व्रताच्युतः भूयो निर्वेदमापन्नश्चरेच्चान्द्रायणं व्रतम् विदिनाशास्त्रदृष्टेन संवत्सरमिति श्रुतिः ततः संवत्सरस्यान्त्ये भूय प्रक्षीण कल्मषः भूयो निर्वेदमापन्नश्चरेच्चान्द्रायणं व्रतम् अहिंसा सर्वभूतानां कर्मणामनसा गिरा अकामादपि हिंसेत यदि भिक्षु पशून्मृगान् कृच्छ्राति कृच्छ्रं कुर्वेत चान्द्रायणमतीपि वा स्कन्धेधीन्द्रियदौर्बल्या स्त्रियं दृष्ट्वा यतिर्यदि तेन धारयितव्या वै प्राणायामास्तु षोडश
देवास्कन्नस्य विप्रस्य प्रायश्चित्तं विधीयते त्रिरात्रमुपवासश्च प्राणायामशतं तथा रात्रौ स्कन्नः शुचिस्रोतो रात्रौ स्कन्नः शुचिस्रातो द्वादशैव तु धारणाः प्राणायामेन शुद्धात्मा विरज जायते द्विजः एकान्नं मधुमांसं बाह्यामश्राद्धं तथैव च अभोज्यानीयतीनां च प्रत्यक्षलवणानि च एकैकातिक्रमे तेषां प्रायश्चित्तं विधीयते प्राजापत्येन कृच्छ्रेण ततपापात् प्रमुच्यते व्यतिक्रमाच्च एके चेत् वाङ्मनकाय सम्भवम् तद्भिः सह विनिश्चित्य यद्ब्रूयुस्तत्समाचरेत् विशुद्धबुद्धि समलोष्टकाञ्चनः समस्तभूतेषु चरन् समाहितः ध्यानं ध्रुवं शाश्वतमव्ययं सतां परं स गत्वा न पुनर्हि जायते इति श्रीमहापुराणे वायुप्रोक्ते यति प्रायश्चित्तविधेर्नामाष्टादशोऽध्यायः।